श्री आदिशङ्कराचार्यविरचित अर्धनारीश्वरस्तोत्रम् चाम्बेय गौराट् शरीरकायै धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिकाकुङ्कुमचर्चितायै चितारजपुञ्जविचिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय जनत्कनत्कङ्कनूपुरायै पादाब्जराजत्खणिनूपुराय ेमाङ्गदायै भुजगाङ्गदाय नमः च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमाला कलितालकायै कपालमालाकितकन्दराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अम्भोदरश्यामलकुन्तलायै तटित्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुगलास्य कायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीतरत्नोज्ज्वलकुण्डलायै पुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत्पटेदष्टकमिष्टतं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालम् भूया सदा तस्य సమస్త సిద్ధి ఫలశ్రుతి ఈ స్తోత్రాన్ని భక్తితో చదివిన వారికి భూమిపై చిరంజీవులై గౌరవాన్ని సౌభాగ్యాన్ని భార్యాభర్తల మధ్య అన్యోన్యతను కలుగుజేయు స్వస్తి